नमो तस् भगवतो अरहतो सम्म संबुद्धः नमो तस् भगवतो अरहतो सम्म संबुद्धः नमो तस् भगवतो अरहतो सम्म सं यं महाकस्सपतेरो परितं मुनिशन्ति का श्रुत्वा तस्मिङ्खनियेव अहोसि निरुपद्धभो भुज्झङ्गलसंयुतं परित्थं थं भना मही एवं मे सुतं एकं समयं भगवा राजगहे विहरति बेलुबणि कलंदकनिबापी तेन कोपनसमये न आयच्छ्म महाकश्यपो पिप्पले गुहायं विहरति आबादिको होतिदुःखितो मल्हगिलनु अत को भगवासयन्नसमयं पतिसल्लानाबुट्टितो येनायच्मा महाकस्य पोतेनुपशङ्कमि उपसङ्कमित्वा पैयत्ते आसने निसीदिये निसज्जको भगवा आयचमन्तं महाकस्पङ्गेतदभोच कच्चिते कस्सप खमनीयं कच्चियापनीयं कच्चिदुःखावेदना पटिक्खमन्ति नो अभिक्षमन्ति पटिखमोऽसानं पञ्जायति नो अभिक्मो न मे भन्ते कमनीयं नायापनीयं बल्ह मे दुःखवेदना अभिक्रमन्ति नो पटिक्कमन्ति नोपटिकमोति सा पञ्जायते नो सत्थि मे कस्पा बुद्धङ्गा मया सम्मदक्खात भाविता बाहुलीकता अज्ञाय सम्बोधाय निबनाय सम्बधन्ते कथमे सत् सत्यसम्बुद्धं को कस्प मया सम्मदःखातो भावितो बहुलेकतु अभियासम्बोधाय निभानाय सम्बद्धते धर्मविचयसम्बुद्धं गो को कस्प मया सम्मदखातो भावितो बहुले कतु अभियसम्बोधाय निभानाय सम्वर्तते वीर्यसम्बुद्धङ्गो को कस्प मया सम्मदखातो भावितो बहुलीकतो अभियाय सम्बोधाय निभानाय सम्बत्तते पेत्सम्बुध्झङ्गो कोकस्प मय सम्म दक्षतो भावितो बहुलेकतो अभिय्य सम्बोधाय निभानाय सम्बत्तते पशद्य सम्बुध्झङ्गो को कस्प मय सम्मदक्खतो भावितो बहुलेकतो अभिया सम्बुदाय निभानाय समाधि समाधिसम्बुद्धङ्गो को कसपा मया सम्मदखातो भावितो बहुलेकतो अभियाय सम्बुधाय निब्बानाय सम्बद्धते उपेक्षा सम्बुद्धङ्गो को कस्प मय बाबितो बहुले बहुलेखतो अभिय्य सम्बोधाय निबनाय सम्वर्तते इमेको को कस्प मया सम्मदखता भाविता बहुलीकता अभिय्य सम्बोधाय निभानाय सम्बद्धी ते तग्गभगवा भुजङ्गा तग सुगता बुद्धङ्गा ते इदमवोच भगवा अत्तमनु आयच्मा यच्छमा महाकस्पो भगवतो भासितम् अभिनन्दी बुट्टाहि चायष्मा तम्हा आबाद तता चायष्मतो महाकस्पस्सा सु आबादो अहोसीति सीति एतेन सच्चवज्जीना सुत्तिते होतु तु सब्द एतेन सच्चवज्जीना रोगभय अन्तराय उपध विनाशन्तु एतेन सच्छबज्जीना होतु ते जयमङ्गला